अस्य श्रीमहाकालशनि स्तोत्रमन्त्रस्य पिप्पलादऋषिः अनुष्टुप् चन्दः चम्बीजम् आयसी शिक्तिः कालपुरुषायते कीलकं शनिग्रहप्रीत्यर्धे पाठे विनियोगः अङ्गन्यासः ॐ महोग्राय नमः मूर्ध्नि ॐ वैवस्वताय नमः मुखे ॐ मन्दगमनाय नमः गणे ॐ महाग्रहाय नमः बाहुभ्याम् महाकालाय नमः हृदये ॐ कृशतनवे नमः गुह्ये ॐ गुडुचराय नमः जानवी ॐ शिनेश्चराय नमः पादुन्दाभ्यां नमः ं सिनिश्चराय नमः सिनिश्चराय नमः सिनिश्चराय नमः नीलाद्रिशोभाञितदिव्यमूर्तिः खड्गी त्रिदण्डीशरचापहस्तः शिम्भुं महाकालस्य निपुरारिः जयत्वशेषासुरनाशकारी नमःकालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्पा कालरूपञ्च भैरवं मृत्युञ्जयौ महाकालं नमस्यामि सिनिश्चरम् दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जेयं महाकालं नमस्यामि शिनेश्चरं भर्तारं ग्रहदोषाणां फलानामधिकारिणं मृत्युञ्जेयं महाकालं नमस्यामि शिनेश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालम् नमस्यामि शरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालम् नमस्यामि शेश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मुरुच्चु मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरम् कालरूपेण संसारं भक्षयन्तं महाग्रहम् मृत्युञ्जयं महाकालम् नमस्यामि सिनेश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालम् नमस्यामि ग्रहाणां ग्रहभूतानां सर्वग्रहनिवारणं मृत्युं जयं महाकालं नमस्यामि सिनेश्चरम् <laughs> कालस्य वशगाः सर्वेण कालः कस्यचिद्वचः तस्मात् त्वां कालपुरुष प्रणतोऽस्मि सिनेश्चर कालदेव जगत्सर्वं काल एव विलीयते कालरूपस्वयं शिम्भुः कालात्माग्रहदेवता चण्डीशो रुद्रढाकिन्यां क्रान्तश्चण्डीश उच्यते कलितो नद्यां समारूढोरसाधिपः చంండీశుక సంయులి పునః క్షితజస్తమీశోభీ స్థిరాత్మా విద్యుదాయుధ నమన్ మనుషా శనితుష్కర శివే అష్టోత్తరశతం మనుమేనం జపే నర यः पटे सृणया द्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव शतवर्षावधिप्रिये शिं नमः अस्य श्रीमहाकालशनि पिप्पलाद ऋषिः अनुष्टुप् चन्दः चम्बीजम् आयसी शिक्तिः कालपुरुषायते कीलकं शनिग्रहप्रीत्यर्धे पाठे विनियोगः अङ्गन्यासः ॐ महोग्राय नमः मूर्ध्नि ॐ वैवस्वताय नमः मुखे ॐ मन्दगमनाय नमः गणे ॐ महाग्रहाय नमः बाहुभ्याम् ॐ महाकालाय नमः हृदये ॐ कृशतनवे नमः गुह्ये ॐ बुडुचराय नमः जानवी ॐ शिनेश्चराय नमः पादुंदाभ्यां नमः ं सिनिश्चराय नमः सिनिश्चराय नमः सिनिश्चराय नमः नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गी त्रिदण्डीशरचापहस्तः शिम्भुं महाकालस्य निपुरारिः जयत्वशेषासुरनाशकारि नमःकालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्पा च भैरवं मृत्युञ्जयौ महाकालं नमस्यामि सिनेश्चरम् दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जेयं महाकालं नमस्यामि शेश्चरम् अत्तारं ग्रहदोषाणां फलानामधिकारिणं मृत्युञ्जेयं महाकालं नमस्यामि शेश्चरम् कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शेश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शेश्चरम् कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनेश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनिश्चरम् कालरूपेण संसारं भक्षयन्तं महाग्रहम् मृत्युञ्जयं महाकालं नमस्यामि सिनेश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि ग्रहाणां ग्रहभूतानां सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शेश्चरं <laughs> कालस्य वशगाः सर्वेण कालः कस्यचिद्वचः तस्मात् त्वां कालपुरुष प्रणतोऽस्मि कालदेव जगत्सर्वं, काल एव विलीयते कालरूपस्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रढाकिन्यां क्रान्तश्चण्डीश उच्यते कलितो नद्यां समारूढोरसाधिपः చండీశసుక సంయుక్ జియాలి పునః క్షితజస్తమీశోభీ స్థిరాత్మా విద్యుదాయ నమంతో మనుషా శనితుష్కర శివే ఆద్యంతే శను మేనం జపే నర यः पटेत्ृणया द्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव शतवर्षावधिप्रिये शिं शनिश्चराय नमः अस्य श्रीमहाकालशनि स्तोत्रमन्त्रस्य पिप्पलादऋषिः अनुष्टुप् चन्दः चम्बीजम् आयसी शिक्तिः कालपुरुषायते कीलकं शनिग्रहप्रीत्यर्धे पाठे विनियोगः न्यासः ॐ महोग्राय नमः मूर्ध्नि ॐ वैवस्वताय नमः मुखे ॐ मन्दगमनाय नमः गळे ॐ महाग्रहाय नमः बाहुभ्याम् ॐ महाकालाय नमः हृदये ॐ कृशतनवे नमः गुह्ये ॐ बुडुचराय नमः जानवी ॐ शिनेश्चराय नमः पादुंदाभ्यां नमः ं सिनिश्चराय नमः सिनिश्चराय नमः सिनिश्चराय नमः नीलाद्रिशोभाञ्चितदिव्यमूर्तिः खड्गी त्रिदण्डीशरचापहस्तः शिम्भुं महाकालस्य निपुरारिः जयत्वशेषासुरनाशकारि नमःकालशरीराय कालनुन्नाय ते नमः कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः अखण्डदण्डमानाय त्वनाद्यन्ताय वै नमः कालदेवाय कालाय कालकालाय ते नमः निमेषादिमहाकल्पा च भैरवं मृत्युञ्जयौ महाकालं नमस्यामि सिनेश्चरम् दातारं सर्वभव्यानां भक्तानामभयङ्करं मृत्युञ्जेयं महाकालं नमस्यामि शिनेश्चरं कत्तारं ग्रहदोषाणां फलानामधिकारिणं मृत्युञ्जेयं महाकालं नमस्यामि शिनेश्चरं कत्तारं सर्वदुःखानाम् दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शेश्चरम् सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युंजयं महाकालं नमस्यामि शेश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनेश्चरम् अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनेश्चरं कालरूपेण संसारम् भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शिनेश्चरम् दुर्निरीक्ष्यं स्थूलरोमं भीषणं दीर्घलोचनम् मृत्युञ्जयं महाकालं नमस्यामि शिनेश्चरम् ग्रहाणां ग्रहभूतानाम् सर्वग्रहनिवारणम् मृत्युञ्जयं महाकालम् नमस्यामि शिनेश्चरम् <laughs> कालस्य वशगाः सर्वेण कालः कस्यचिद्वचः तस्मात् त्वां कालपुरुष प्रणतोऽस्मि सिनेश्चरा <laughs> कालदेवजगत् सर्वम् काल एव विलीयते कालरूपस्वयं शम्भुः कालात्मा ग्रहदेवता चण्डीशो रुद्रढाकिन्यां क्रान्तश्चण्डीश उच्यते कलितो नद्यां समारूढोरसाधिपः चण्डीशः सुखसंयुक्तो జిహ్వయాలి పునః క్షితజస్తమీశోభీ స్థిరాత్మా విద్యుదాయుధ నమన్ మనుషా శనితుష్కర శివే ఆదే అష్టోత్తర శనుపే నర यः पटेत् शृणया द्वापि ध्यात्वा सम्पूज्य भक्तितः तस्य मृत्युभयं नैव शतवर्षावधिप्रिये शिं शनिश्चराय नमः महा। इति महाकालशनिस्तोत्रम् सम्पूर्णम्